श्रीवरसिद्धिविनायक अष्टोत्तरशतनामावळी श्रीकाणिपाकनिलयाय नमः ॐ वरप्रदाय शेखप्रियाय नमः ॐ नित्योत्सवाय नमः ॐ बाहुदातीरस्थाय नमः ॐ भक्ताभीष्टफलप्रदाय नमः ॐ मोकान्धबधिरात्रिहरणाय नमः सत्यप्रमाणसद्यः फलप्रदाय नमः ॐ मुद्गान्धप्रियाय नमः ॐ दूर्वाभिर्वप्रियाय नमः दोहनित्यसंसेविताय नमः ॐ भानुकोटिप्रकाशाय शिवपुत्राय नमः ॐ मातापितृसंसेवनापुण्यफलब्ध अग्रजन्माभिज्ञाय नमः ॐ गणाधीशाय नमः ॐ वक्रतुण्डाय वेदस्वरूपाय नमः ॐ वेदान्तरूपाय नमः ॐ उद्रिक्ताय नमः ॐ जयाय नमः ॐ ृताय नमः ॐ विग्नह्रे नमः ॐ ब्रह्मोत्सवरताय नमः ॐ वटवे नमः ॐ गुरवेमन्मथाय नमः ॐ इक्षुप्रियाय नमः ॐ पानकप्रियाय नमः ॐ परमान्नप्रियाय नमः ईशप्रियाय नमः ॐ सर्वरोगविनाशकाय नमः ॐ साक्षिणे नमः ॐ सर्वोपद्रवनिवारकाय नमः ॐ सामगानप्रियाय नमः ॐ मूलाधाररूपाय नमः ॐ मोक्षप्रदात्रे नमः ॐ मख्यनाशाय सर्वाय नमः ॐ श्रीकाणिपाकसौभाग्याय नमः ॐ सकलसम्पत्प्रदाय नमः ॐ प्रज्ञानघनरूपाय नमः विज्ञानदायिने नमः ॐ समस्तजगदाय नमः ॐ पूर्णरूपाय नमः ॐ पूर्णवरदाय नमः ॐ समस्तदेव पञ्चहस्ताय नमः ॐ स्वयंभुवे नमः ॐ अखिलाण्डकोटिब्रह्माण्डनायकाय नमः ॐ श्रीकाणिपाकस्वयंभुवरसिद्धिविनायकाय नमः ॐ श्रीवरसिद्धिविनायक अष्टोत्तरशतनामावलि